श्री गणेशाय नमः। अथ एकादशोऽध्याय। ऋषे ऊचुः सूत सूत महाभाग व्यास शिष्ये नमोस्तुते। श्राविता हे अद्भुता शैवी कथा परम पावनी। तच्चाद्भुता महादिव्या लिंगोत्पत्ति श्रुता शुभा। श्रुत्वा यस्याः प्रभावं च दुःखनाशो भवेत् हि। ब्रह्मनारद संवादम अनुसृत्य दयानिधि शिवार्चन विधिं ब्रूहि येन तुष्टो भवेत् शिवा। ब्राह्मणैः क्षत्रियैः वैश्यैः शूद्रैः वा पूज्यते शिवा। कथं कार्यं च तद्ब्रूहि यथा व्यासमुखात् श्रुतं। तच्छ्रुत्वा वचनं तेषां शर्मदं श्रुतिसम्मतम्। उवाच सकलं प्रीत्या मुनिप्रश्नानुसारता। सूतुवाच साधु पृष्टं भवद्भिश्च तत्र रहस्यं मुनीश्वर। तदहं कथयामि अद्य यथा बुद्धि यथा श्रुतं। भवद्भिः पृच्छ्यते यत् वत् तथा व्यासेन वै पुरा। पृष्टिं कुमाराय तच्छ्रुतं ह्योपन्निना। ततो व्यासेन वै श्रुत्वा शिवपूजादिकं च यत् मह्यं च पाठितं तेन लोकानां हितकाम्यया। तच्छ्रुतं च एव कृष्णेन ह्यौपमन्योर्महात्मना। तदयं कथयिष्यामि यथा वदत्पुरा। ब्रह्मोवाच शृणु नारद। वक्ष्यामि संक्षेपात् लिङ्गपूजनं। वक्तुं वर्षशतेनापि न शक्यं विस्तरान् मुने। एवं तु शाङ्करं रूपं सुखं स्वच्छं सनातनं। पूजयेत् परया भक्त्या सर्वकामफलाप्तये। दारिद्र्यं रोगदुःखं च पीडनं शत्रुसम्भवं। पापं चतुर्विधं तावत् यावत् न अर्चयेते शिवं। सम्पूजिते शिवे देवे सर्वदुःखं विलीयते। सम्पद्यते सुखं सर्वं पश्चान्मुक्तिर्वाप्यते। ये वै मानुष्यमाश्रित्य मुख्यं सन्तानता सुखं। तेन पूज्यो महादेवा सर्वकार्यार्थसाधका। ब्राह्मणा क्षत्रिया वैश्या शूद्राश्च विधिवत्क्रमात् शङ्करार्चां प्रकुर्वन्तु सर्वकामार्थसिद्धये। प्रातःकाले समुत्थाय मुहूर्ते ब्रह्मसंज्ञके गुरोश्च स्मरणं कृत्वा शम्भोश्चैव तथा पुनः। तीर्थानां स्मरणं कृत्वा ध्यानं च एव हरेः अपि। ममापि निर्जराणां वै मुन्यादीनां तथा मुने। तथा स्तोत्रं शम्भुनां गृह्यात् विधिपूर्वकं। तथोत्थाय मलोत्सर्गं दक्षिणस्यां चरेत् दिशि। एकान्ते तु विधिं कुर्यान् मलो उत्सर्गस्य तच्छ्रुतं। तदेव कथयामि अद्य शृण्वादाय मनो मुने। शुद्धामृतं द्विजो लिप्यात् पञ्चवारं विशुद्धये। क्षत्रियश्च चतुर्वारं वैश्यो वात्रयं तथा। शूद्रो द्विवारं च मृदं गृह्णात् विधिशुद्धये। गुदेवाथ सकृत्लिङ्गे वारम् एकं प्रयत्नता। 10 वारं वामहस्ते 7 वारं द्वयोस्तथा। प्रत्येकं पादयोस्तात् त्रिवारं करयो पुनः। स्त्रीभिश्च शूद्रवत्कार्यं मृदाग्रणम् उत्तमं। हस्तौ पादौ च प्रक्षाल्य पूर्ववत् मृदम् आहरेत्। दन्तकाष्ठं तथा कुर्यात् स्ववर्णक्रमतो नरा। विप्राः कुर्यात् दन्तकाष्ठं 12 मानता। 11 राजा वैश्य कुर्यात् 10 शूद्रो 9 कुर्यात् इति मानमिदं स्मृतं। कालदोषं विचार्यैव मानदुष्टं विवर्जयेत्। षष्ट्याध्यायश्च नवमी व्रतमस्तं रवेर्दिनं। तथा श्राद्धदिनं तात् निषिद्धं रथावग्नि। स्नानं तु विधिवत्कार्यं
तीर्थादिषु क्रिमेण तु देशकालविशेषेण स्नानं कार्यं समन्त्रकम् आचम्य प्रथमं तत्र धोतं वस्त्रं च धारयेत् एकान्तेषु स्थले स्थित्वा सन्ध्याविधिं यथाचरेत् यथा योग्यं विधिं कृत्वा पूजाविधिम् अर्थारभेत् मनस्तु सुस्तरं कृत्वा पूजागारं प्रविश्य च पूजाविधिं समादाय स्ववासने उपविश्य वै न्यासादिकं विद्यायादौ पूजयेत् क्रमशोहरं प्रथमं च गणाधीशं द्वारपालांस्तथैव च दिक्पालांश्च सुसम्पूज्य पश्चात् पीठं प्रकल्पेत् अथवाष्टदलं कृत्वा पूजाद्रव्यसमीपता उपविश्य ततस्तत्र च उपवेश्य शिवं प्रभुं त्र्यम् आचमनं कृत्वा प्रक्षाल्य च पुनः करो प्राणायाममन्त्रं कृत्वा मध्ये ध्यायेत् च त्र्यम्बकं पञ्चवक्त्रं दशभुजं शुद्धास्फटिकसन्निधमं सर्वाभरणसंयुक्तं व्याघ्रचर्मोत्तरीयकम् तस्य सारूप्यतां स्मृत्वा दहेत् पापं नरः सदा शिवं तथा समुत्थाप्य पूजयेत् परमेश्वरं देहशुद्धिं तथा कृत्वा मूलमन्त्रं न्यसेत् क्रमात् सर्वत्र प्रणवेनैव षडङ्गन्यासमाचरेत् कृत्वा यदि प्रयोगं च तथा पूजां समारभेत् पादमार्घ्याचमनार्थं च पात्राणि च प्रकल्पेत् स्थापयेत् विविधान् कुम्भान् नवधीमान् यथाविधि दर्भैराच्छाद्य तैरेव संस्थाप्य अभ्योक्ष्यवारिणा तेषु तेषु च सर्वेषु क्षिप्येतोऽयं सुशीतलं प्रणवेन क्षिप्येतेषु द्रव्याण्यलोक्य बुद्धिमान् उशीरं चन्दनं च एव पाध्येतु परिकल्पेत् जाति कंकोल कर्पूरवट मूलतमलालकं चूर्णयित्वा यथा न्यायं क्षिपेद् आचमनीयके एतत् सर्वेषु पात्रेषु दापयेत् चन्दनान्वितं पार्श्वयो देवदेवस्य नन्दीशं तु समर्चयेत् गन्धैः धूपैस्तथा दीपैः विविधैः पूजयेत् शिवं लिङ्गशुद्धिं तथा कृत्वा मुदा युक्तो नरस्तदा यथोचितं तु मन्त्रोघैः प्रणवादिनम् औन्तकैः कल्पयेदासनं स्वस्ति पद्मादि प्रणवेन तु तस्मात् पूर्वदिशं साक्षात् अणिमामयमक्षरं लघिमा दक्षिणं च एव महिमा पश्चिमं तथा प्राप्तिश्चैवोत्तरं पत्रं प्राकम्प्यं पावकस्य च ईशित्वं नैऋतं पत्रं वशित्वं वायुगोचरे सर्वज्ञत्वं तथैव शान्यं कणिका सोम उच्यते सोमस्य अध्यस्तथा सूर्यास्तस्य अधा पावकस्त्वं धर्मादीनपि तस्याधौ भवता कल्पेत क्रमात् अव्यक्तादि चतुर्दिक्षु सोमस्यान्ते गुणत्रयं सद्योजातं प्रवक्ष्यामि इति आवहे परमेश्वरं वामदेवेन मन्त्रेण तिष्ठेत् चैव आसनोपरि सान्निध्यं रुद्रगायत्रा अघोरेण निरोधयेत् ईशाना सर्वविद्यानाम् इति मन्त्रेण पूजयेत् पाद्यम् आचमनीयं च विद्यायातर्जं प्रदापयेत् स्थापयेत् विधिना रुद्रं गन्धचन्दनवारिणा पञ्चगव्ये विद्यानेन ग्रहे पात्रे अभिमन्त्र्य च प्रणवेनैव गव्येन स्नापयेत् पैसा च तं दध्ना च मधुना च एव तथा च अक्षुरसेन तु घृतेन तु तथा पूज्ये सर्वकामहितावहं पुण्यै द्रव्यै महादेवं
अभिषेचयेत् पवित्रजलभाण्डेषु मन्त्रसातोऽयं क्षिपेत् तथा शुद्धीकृत्य यथा न्यायं सितवस्त्रेण साधका तावद्दूरं न कर्तव्यं न यावत् चन्दनं क्षिपेत् तण्डुलैः सुन्दरैस्तत्र पूजयेत् शङ्करं मुदा कुशापा कुशापा मार्गकर्पूरजाति चम्पकपाटलैः करवीरैः साथितैश्चैव मल्लिका कमलोत्पलैः अपूर्वपुष्पैः विविधैश्चन्दनाद्यैस्तथैव च जलेन जलधाराश्च कल्पेतु परमेश्वरी पात्रैश्च विविधैस्देवं स्नापयेतु महेश्वरं मन्त्रपूर्वं प्रकर्तव्या पूजा सर्वफलप्रदा मन्त्रांश्च तुभ्यं तांस्तात सर्वकामार्थसिद्धये प्रवक्ष्यामि समासेन सावधानतया शृणु पाठ्यमानेन मन्त्रेण तथा वाङ्मयकेन च रुद्रेण नीलरुद्रेण सुशुक्लेन शुभेन च होतारेण तथा शीर्षा शुभेनार्थवर्णेन च शान्तया वाथ पुनः शान्तया ह्या अरुणेन च अर्थाभिष्टेन साम्ना च तथा देवव्रतेन च रथान्तरेण पुष्पेण सूक्तेन प्रस्तुतेन च मृत्युञ्जयेन मन्त्रेण तथा पञ्चाक्षरेण च जलधारा सहस्रेण शतेन एकोत्तरेण वा कर्तव्या वेदमार्गेण नाम विवार्थ वा पुनः ततश्चन्दन पुष्पादि रोपणीयं शिवोपरि दामयेत प्रणवेनैव मुखवासादिकं तथा स्फटिकसङ्काशं देवं निष्कलमक्षयं कारणं सर्वलोकानां सर्वलोकमयं परं ब्रह्मोन्द्रोपेन्द्र विष्णुवाध्येयपि देवैः अगोचरं वेदविधिभिर्हि वेदान्ते त्वगोचरम् इति स्मृतम् आदिमध्यान्तरहितं भेषजं सर्वरोगिणां शिवतत्त्वम् इति ख्यातं शिवलिङ्गं व्यवस्थितं प्रणवेनैव मन्त्रेण पूजयेत् लिङ्गं मूर्धनि धूपैः दीपैश्च नैवेद्यैश्च ताम्बूलैः सुन्दरैस्तथा नीराजनेन रम्येण यथोक्तविधिना तथा नमस्कारैः स्तवैश्च अन्यैः मन्त्रैः नानाविधैरपि अर्घ्यं दत्त्वा तु पुष्पाणि पादयोः सुविक्रीय च प्रणिपत्य च देवेशमात्मनाराधयेत् शिवम् हस्ते गृहीत्वा पुष्पाणि समुत्थाय कृताञ्जलिः प्रार्थयेत् पुनरीशानं मन्त्रेणानेन शङ्करम् अज्ञानाद्यधीवा मानाद्यपूजादिकं मया कृतं तदस्तु सफलं कृपया तव शङ्कर पठित्वा एवं च पुष्पाणि शिवोपरि मुदा न्यसेत् तथा स्वस्त्ययननं कृत्वा याशिषो विविधास्तथा मार्जनं तु तथा कार्यं शिवस्योपरि वै पुनः नमस्कारं तथा शान्तिं पुनराचमनाय च अघोरमन्त्रम् उच्चार्य नमस्कारं प्रकल्पेत् प्रार्थयेत् च पुनस्तत्र सर्वभावसमन्विता शिवे भक्तिर्भवे भवे अन्यथा शरणं नास्ति त्वमेव शरणं मम इति सम्प्रार्थ्य देवेशं सर्वसिद्धिप्रदायकं पूजयेत् परया भक्त्या गलनादैर्विशेषता नमस्कारं तथा कृत्वा परिवारगणैः सह प्रहर्षम् अतुलं लब्ध्वा कार्यं कुर्यात् यथा सुखम् एवं या पूजयेत् नित्यं शिवभक्तिपरायणा तस्य वै सकला सिद्धिर्जायते तु पदे पदे वाग्मी सा जायते तस्य मनोभीष्टफलं ध्रुवं रोगं दुःखं च शोकं च ह्य उद्वेगं कृत्रिमं तथा कौटिल्यं च करं च एव यत् दुःखम् उपस्थितं तद्दुःखं नाश्यति एव महादेवा शिवा परा
कल्याणं जायते तस्य शुक्लपक्षे यथा शशि वर्धते सद्गुणस्तत्र ध्रुवं शङ्करपूजनात् इति पूजा विधि शम्भो प्रोक्तस्तु मुनिः सत्तम अतः परं च शुश्रूषु किं पृष्टासि च नारद इति श्री शिव महापुराणे द्वितीयां रुद्रसंहितायां प्रथमखण्डे षष्ठ्योपाख्याने शिवपूजा विधि वर्णनं नाम एकादशोऽध्यायः। ओम नमः शिवाय। शिवजी सदा सहाय। ओम नमः शिवाय। गुरुजी सदा सहाय। जय गुरुजी।